अथैकविंशः सर्गः। तथा तु विलपन्तीं तां कौसल्यां राममातरम् उवाच लक्ष्मणो दीनस्तत्कालसदृशं वचः न रोचते ममाप्येतदार्ये यद्राघवो वनम् त्यक्त्वा राज्यश्रियं गच्छेत् स्त्रिया वाक्यवशं गतः विपरीतश्च वृद्धश्च विषयैश्च प्रदर्शितः नृपः किमिव न ब्रूयाच्चोद्यमानः समन्मथः नास्यापराधम् पश्यामि नापि दोषम् तथाविधम् येन निर्वास्यते राष्ट्राद्वनवासाय राघवः न तम् पश्याम्यहम् लोके परोक्षमपि यो नरः स्वमित्रोऽपि निरस्तोऽपि योऽस्य दोषमुदाहरेत् देवकल्पमृजम् दान्तम् रिपूणामपि वत्सलम् अवेक्षमाणः को धर्मम् त्यजेत् पुत्रमकारणात् तदिदम् वचनम् राज्ञः पुनर्बाल्यमुपेयुषः पुत्रः को हृदये कुर्याद्राजवृत्तमनुस्मरन् यावदेव न जानाति कश्चिदर्थमिमम् नरः तावदेव मया सार्धमात्मस्थम् कुरु शासनम् मया पार्श्वे स धनुषा तव गुप्तस्य राघव कः समर्थोऽधिकम् कर्तुम् कृतान्तस्येव तिष्ठतः निर्मनुष्यामि माम् सर्वामयोध्याम् मनुजर्षभ करिष्यामि शरैस्तीक्ष्णैर्यदि स्थास्यति विप्रिये भरतस्याथ पक्ष्यो वा यो वास्य हितमिच्छति सर्वांस्तांश्च वधिष्यामि मृदुर्हि परिभूयते प्रोत्साहितोऽयम् कैकेय्या सन्तुष्टो यदि नः पिता अमित्रभूतो निःसङ्गम् वध्यताम् वध्यतामपि गुरोरप्यवलिप्तस्य कार्याकार्यमजानतः उत्पथम् प्रतिपन्नस्य कार्यम् भवति शासनम् बलमेष किमाश्रित्य हेतुम् वा पुरुषोत्तम दातुमिच्छति कैकेय्या उपस्थितमिदम् तव त्वया चैव मया चैव कृत्वा वैरमनुत्तमम् कास्य शक्तिश्रियम् दातुम् भरतायारिशासना अनुरक्तोऽस्मि भावेन भ्रातरम् देवि तत्त्वतः सत्येन धनुषा चैव दत्तेनेष्टेन ते शपे दीप्तमग्निमरण्यम् वा यदि रामः प्रवेक्ष्यति प्रविष्टम् तत्र माम् देवि त्वम् पूर्वमवधारय हरामि वीर्याद्दुःखम् ते तमः सूर्य इवोदितः देवी पश्यतु मे वीर्यम् राघवश्चैव पश्यतु हनिष्ये पितरम् वृद्धम् कैकेय्यासक्तमानसम् कृपणम् च स्थितम् बाल्ये वृद्धभावेन गर्हितम् एतत्तु वचनम् श्रुत्वा लक्ष्मणस्य महात्मनः उवाच रामम् कौसल्या रुदतीशोकलालसा भ्रातुस्ते वदतः पुत्रलक्ष्मणस्य श्रुतम् त्वया यदत्रानन्तरम् तत्त्वम् कुरुष्व यदि रोचते न चाधर्म्यम् वचः श्रुत्वा सपत्न्या मम भाषितम् विहाय शोकसन्तप्ता गन्तुमर्हसि मामितः धर्मज्ञ इति धर्मिष्ठधर्मम् चरितुमिच्छसि शुश्रूषमामि हस्तत्वम् चरधर्ममनुत्तमम् शुश्रूषुर्जननीम् पुत्रः स्वगृहे नियतो वसन् परेण तपसा युक्तः काश्यपस्त्रिदिवम् गतः यथैव राजा पूज्यस्ते गौरवेण तथा ह्यहम् त्वाम् साहम् नानुजानामि न गन्तव्यमितो वनम् त्वद्वियोगान्न मे कार्यम् जीवितेन सुखेन च त्वया सह मम श्रेयस्तृणानामपि भक्षणम् यदि त्वम् यास्यसि वनम् त्यक्त्वा माम् शोकलालसाम् अहम् प्रायमिहासिष्ये न च शक्ष्यामि जीवितुम् ततस्त्वम् प्राप्स्यसे पुत्रनिरयम् लोकविश्रुतम् ब्रह्महत्यामि वा धर्मात् समुद्रः सरिताम् पतिः विलपन्तीम् तथा दीनाम् कौसल्याम् जननीम् ततः उवाच रामो धर्मात्मा वचनम् धर्मसंहितम् नास्ति शक्तिः पितुर्वाक्यम् समतिक्रमितुम् मम प्रसादये त्वाम् शिरसा गन्तुमिच्छाम्यहम् वनम् ऋषिणा च पितुर्वाक्यम् कुर्वता वनचारिणा गौर्हता जानता धर्मम् कण्डुना च विपश्चिता अस्माकम् तु कुले पूर्वम् सगरस्याज्ञया पितुः
खनद्भिः सागरैर्भूमिमवाप्तः सुमहान्वधः जामदग्न्येन रामेण रेणुका जननी स्वयम् कृत्ता परशुनारण्ये पितुर्वचनकारणात् एतैरन्यैश्च बहुभिर्देवि देवसमैः कृतम् पितुर्वचनमक्लीबम् करिष्यामि पितुर्हितम् न खल्वेतन्मयैकेन क्रियते पितृशासनम् एतैरपि कृतम् देवि ये मया परिकीर्तिताः नाहम् धर्ममपूर्वम् ते प्रतिकूलम् प्रवर्तये पूर्वैरयमभिप्रेतो गतो मार्गोऽनुगम्यते तदेतत्तु मया कार्यम् क्रियते भुवि नान्यथा पितुर्हि वचनम् कुर्वन्न कश्चिन्नामहीयते तामेव मुक्त्वा जननीम् लक्ष्मणम् पुनरब्रवीत् वाक्यम् वाक्यविदाम् श्रेष्ठः श्रेष्ठः सर्वधनुष्मताम् तव लक्ष्मण जानामि मयि स्नेहमनुत्तमम् विक्रमम् चैव सत्त्वम् च तेजश्च सुदुरासदम् मम मातुर्महद्दुःखमतुलम् शुभलक्षणा अभिप्रायम् न विज्ञाय सत्यस्य च शमस्य च धर्मो हि परमो लोके धर्मे सत्यम् प्रतिष्ठितम् धर्मसंश्रितमप्येतत्पितुर्वचनमुत्तमम् संश्रुत्य च पितुर्वाक्यम् मातुर्वा ब्राह्मणस्य वा न कर्तव्यम् वृथा वीरधर्ममाश्रित्य तिष्ठत सोऽहम् न शक्ष्यामि पुनर्नियोगमतिवर्तितुम् पितुर्हि वचनाद्वीरकैकेय्याहम् प्रचोदितः तदेताम् विसृजानार्याम् क्षत्रधर्माश्रिताम् मतिम् धर्ममाश्रयमातैक्ष्ण्यम् मद्बुद्धिरनुगम्यता तमेव मुक्त्वा सौहार्दाद्भ्रातरम् लक्ष्मणाग्रजः उवाच भूयः कौसल्याम् प्राञ्जलिः शिरसा नतः अनुमन्यस्व माम् देवि गमिष्यन्तमितो वनम् शापितासि मम प्राणैः कुरु स्वस्त्ययनानि मे तीर्णप्रतिज्ञश्च वनात् पुनरेष्याम्यहम् पुरीम् ययातिरिव राजर्षिः पुरा हित्वा पुनर्दिवम् शोकः सन्धार्यताम् मातर्हृदये साधुमाशुचः वनवासादिहैष्यामि पुनः कृत्वा पितुर्वचः त्वया मया च वैदेह्या लक्ष्मणेन सुमित्रया पितुर्नियोगे स्थातव्यमेष धर्मः सनातनः अम्बसंभृत्य सम्भारान् दुःखम् हृदि निगृह्य च वनवासकृता बुद्धिर्मम धर्म्यानुवर्त्यताम् एतद्वचस्तस्य निशम्यमाता सुधर्म्यमव्यग्रमविक्लवम् च मृतेव संज्ञाम् प्रतिलभ्य देवी समीक्ष्य रामम् पुनरित्युवाच यथैव ते पुत्रपिता तथाहम् गुरुस्वधर्मेण सुहृत्तया च नत्वानुजानामि न माम् विहाय सुदुःखितामर्हसि पुत्र गन्तुम् किम् जीवितेनेह विना त्वया मे लोकेन वा किम् स्वधया मृतेन श्रेयो मुहूर्तम् तव सन्निधानम् ममैव कृत्स्नादपि जीवलोकात् नरैरिवोल्काभिरपोह्यमानो महागजोऽध्वान्तमभिप्रविष्टः भूयः प्रजज्वालविलापमेवम् निशम्य रामः करुणम् जनन्याः समातरम् चैव विसंज्ञकल्पामार्तम् च सौमित्रिमभिप्रतप्तम् धर्मे स्थितो धर्म्यमुवाच वाक्यम् यथा स एवार्हति तत्र वक्तुम् अहम् हि ते लक्ष्मण नित्यमेव जानामि भक्तिम् च पराक्रमम् च मम त्वभिप्रायमसन्निरीक्ष्य मात्रा सहाभ्यर्दसि मासु दुःखम् धर्मार्थकामाः खलु जीवलोके समीक्षिता धर्मफलोदयेषु ये तत्र सर्वे स्युरसंशयम् मे भार्येव वश्याभिमता सपुत्रा यस्मिंस्तु सर्वे स्युरसन्निविष्टा धर्मो यतः स्यात् तदुपक्रमेत द्वेष्यो भवत्यर्थपरो हि लोके कामात्मता खल्वपि न प्रशस्ता गुरुश्च राजा च पिता च वृद्धः क्रोधात् प्रहर्षादथवापि कामात् यद्व्यादिशेत् कार्यमवेक्ष्य धर्मम् कस्तम् न कुर्यादनृशंसवृत्तिः न तेन शक्नोमि पितुः प्रतिज्ञामिमाम् न कर्तुम् सकलाम् यथावत् स ह्यावयोस्तात गुरुर्नियोगे देव्याश्च भर्ता स गतिश्च धर्मः तस्मिन् पुनर्जीवति धर्मराजे विशेषतः स्वे पथि वर्तमाने
देवी मया सार्धमितो विगच्छेत् कथं स्विदन्या विदवेव नारी सामानुमन्यस्व वनं व्रजन्तं कुरुष्व न स्वस्त्ययनानि देवी यथा समाप्ते पुनराव्रजेयं यथा हि सत्येन पुनर्ययातिः यशो ह्यहं केवलराज्यकारणान्न पृष्ठतः कर्तुमलं महोदयम् अदीर्घकालेन तु देवि जीविते वृणे वरामद्य महीमधर्मतः प्रसादयन्नरवृषभः समातरम् पराक्रमाज्जिगमिषुरेव दण्डकान् अथानुजम् भृशमनुशास्य दर्शनम् चकारताम् हृदि जननीम् प्रदक्षिणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे एकविंशः सर्गः। अथ द्वाविंशः सर्गः। अथ तम् यथयादीनम् सविशेषममर्षितम् सरोषमिव नागेन्द्रम् रोषविस्फारिते क्षणम् आसाद्य रामः सौमित्रिम् सुहृदम् भ्रातरम् प्रियम् उवाचेदम् स धैर्येण धारयन् सत्त्वमात्मवान् निगृह्य रोषम् शोकम् च धैर्यमाश्रित्य केवलम् अवमानम् निरस्यैनम् गृहीत्वा हर्षमुत्तमम् उपक्लृप्तम् यदेतन्मे अभिषेकार्थमुत्तमम् सर्वम् निवर्तय क्षिप्रम् कुरु कार्यम् निरव्ययम् सौमित्रेयोऽभिषेकार्थे मम सम्भारसम्भ्रमः अभिषेकनिवृत्त्यर्थे सोऽस्तु सम्भारसम्भ्रमः यस्यामदभिषेकार्थे मानसम् परितप्यते माता नः सा यथा नः स्यात् सविशङ्का तथा कुरु तस्याः शङ्कामयम् दुःखम् मुहूर्तमपि नोत्सहे मनसि प्रतिसञ्जातम् सौमित्रेऽहमुपेक्षितुम् न बुद्धिपूर्वम् नाबुद्धम् स्मरामीह कदाचन मातॄणाम् वा पितुर्वाहम् कृतमल्पम् च विप्रियम् सत्यः सत्याभिसन्धश्च नित्यम् सत्यपराक्रमः परलोकभयाद्भीतो निर्भयोऽस्तु पिता मम तस्यापि हि भवेदस्मिन् कर्मण्यप्रतिसंहृते सत्यम् नेति मनस्तापस्तस्य तापस्तपेच्च माम् अभिषेकविधानम् तु तस्मात् संहृत्य लक्ष्मण अन्वगेवाहमिच्छामि वनम् गन्तुमितः पुरः मम प्रव्राजनादद्य कृतकृत्या नृपात्मजा सुतम् भरतमव्यग्रमभिषेचयताम् ततः मयि चीराजनधरे जटामण्डलधारिणी गतेरण्यम् च कैकेय्या भविष्यति मनः सुखम् बुद्धिः प्रणीता येनेयम् मनश्च सुसमाहितम् तम् तु नार्हामि सङ्क्लेष्टम् प्रव्रजिष्यामि माचिरम् कृतान्त एव सौमित्रे द्रष्टव्यो मत्प्रवासने राज्यस्य च वितीर्णस्य पुनरेव निवर्तने कैकेय्याः प्रतिपत्तिर्ह कथम् स्यान्मम वेदने यदि तस्यानभावोऽयम् कृतान्तविहितो भवेत् जानासि हि यथा सौम्य न मातृषु ममान्तरम् भूतपूर्वम् विशेषो वा तस्या मयि सुतेऽपि वा सोऽभिषेकनिवृत्त्यर्थैः प्रवासार्थैश्च दुर्वचैः उग्रैर्वाक्यैरहम् तस्या नान्यद्दैवात्समर्थये कथम् प्रकृतिसम्पन्ना राजपुत्री तथा गुणा ब्रूयात् सा प्राकृते वस्त्रीमत्पीड्यम् भर्तृसन्निधौ यदचिन्त्यम् तु तद्दैवम् भूतेष्वपि न हन्यते व्यक्तम् मयि च तस्याम् च पतितो हि विपर्ययः कश्च दैवेन सौमित्रे योद्धुमुत्सहते पुमान् यस्यनुग्रहणम् किञ्चित् कर्मणोऽन्यन्न दृश्यते सुखदुःखे भयक्रोधौ लाभालाभौ भवाभवौ यस्य किञ्चित् तथा भूतम् ननु दैवस्य कर्म तत् ऋषयोऽप्युग्रतपसो दैवेनाभिप्रचोदिताः उत्सृज्य नियमांस्तीव्रान् भ्रश्यन्ते काममन्युभिः असङ्कल्पितमेवेह यद कस्मात् प्रवर्तते निवर्त्यारब्धमारम्भैर्ननु दैवस्य कर्म तत् एतया तत्त्वया बुद्ध्या संस्तभ्यात्मानमात्मना व्याहतेऽप्यभिषेके मे परितापो न विद्यते
तस्मादपरितापः संस्त्वमप्यनुविधाय माम् प्रतिसंहारय क्षिप्रमाभिषेचनिकीम् क्रियाम् एभिरेव घटैः सर्वैरभिषेचन संभृतैः मम लक्ष्मण तापस्ये व्रतस्नानम् भविष्यति अथवा किम् मयैतेन राज्यद्रव्यमयेन तु उद्धृतम् मे स्वयम् तोऽयम् व्रतादेशम् करिष्यति मा च लक्ष्मण सन्तापम् कार्षीर्लक्ष्म्या विपर्यये राज्यम् वा वनवासो वा वनवासो महोदयः न लक्ष्मणास्मिन् मम राज्यविघ्ने माताय वीयस्य विशङ्कितव्या दैवाभिपन्ना न पिता कथञ्चिज्जानासि दैवम् हि तथा प्रभावम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे द्वाविंशः सर्गः। अथ त्रयोविंशः सर्गः। इति ब्रुवति रामे तु लक्ष्मणो वाक्षिरा इव ध्यात्वा मध्यम् जगामाशु सहसा दैन्यहर्षयोः तदा तु बद्ध्वा भ्रुकुटीम् भ्रुवोर्मध्ये नरर्षभः निशश्वासमहासर्पो बिलस्थ इव रोषितः तस्य दुष्प्रतिवीक्ष्यम् तद्भ्रुकुटी सहितम् तदा बभौ क्रुद्धस्य सिंहस्य मुखस्य सदृशम् मुखम् अग्रहस्तम् विधुन्वंस्तु हस्ती हस्तमिवात्मनः तिर्यगूर्ध्वम् शरीरे च पातयित्वा शिरोधरा अग्राक्ष्णावीक्षमाणस्तु तिर्यग्भ्रातरमब्रवीत् अस्थाने सम्भ्रमो यस्य जातो वै सुमहानयम् धर्मदोषप्रसङ्गेन लोकस्यानतिशङ्कया कथम् ह्येतदसम्भ्रान्तस्त्वद्विधो वक्तुमर्हति यथा ह्येवमशौण्डीरम् शौण्डीरः क्षत्रियर्षभः किम् नाम कृपणम् दैवमशक्तमभिशंससि पापयोस्ते कथम् नाम तयोः शङ्का न विद्यते सन्ति धर्मोपधासक्ता धर्मात्मम् किम् न बुध्यसे तयोः सुचरितम् स्वार्थम् शाठ्यात् परिजिहीर्षतोः यदि नैवम् व्यवसितम् स्याद्धि प्रागेव राघव तयोः प्रागेव दत्तश्च स्याद्वरः प्रकृतश्च सः लोकविद्विष्टमारब्धम् त्वदन्यस्याभिषेचनम् नोत्सहे सहितुम् वीर तत्र मे क्षन्तुमर्हसि येनैवमागताद्वैधम् तव बुद्धिर्महामते सोऽपि धर्मो मम द्वेष्यो यत्प्रसङ्गाद्विमुह्यसि कथम् त्वम् कर्मणाशक्तः कैकेयी वशवर्तिनः करिष्यसि पितुर्वाक्यमधर्मिष्ठम् विगर्हितम् यदयम् किल्बिषाद्भेदः कृतोऽप्येवम् न गृह्यते जायते तत्र मे दुःखम् धर्मसङ्गश्च गर्हितः तवायम् धर्मसंयोगो लोकस्यास्य विगर्हितः मनसापि कथम् कामम् कुर्यात् त्वाम् कामवृत्तयोः तयोस्त्वहितयोर्नित्यम् शत्रोः पित्रभिधानयोः यद्यपि प्रतिपत्तिस्ते दैवी चापि तयोर्मतम् तथाप्युपेक्षणीयम् ते न मे तदपि रोचते विक्लवो वीर्यहीनो यः सदैवमनुवर्तते वीराः सम्भावितात्मानो न दैवम् पर्युपासते दैवम् पुरुषकारेण यः समर्थः प्रबाधितुम् न दैवेन विपन्नार्थः पुरुषः सोऽवसीदति द्रक्ष्यन्ति त्वद्य दैवस्य पौरुषम् पुरुषस्य च दैवमानुषयोरद्य व्यक्ता व्यक्तिर्भविष्यति अद्य मे पौरुषः तम् दैवम् द्रक्ष्यन्ति वै जनाः यैर्दैवादाहतम् तेऽद्य दृष्टम् राज्याभिषेचनम् अत्यङ्कुशमिवोद्दामम् गजम् मदजलोद्धतम् प्रधावितमहम् दैवम् पौरुषेण निवर्तये लोकपालाः समस्तास्ते नाद्य रामाभिषेचनम् न च कृत्स्नास्त्रयो लोका विहन्यः किम् पुनः पिता यैर्विवासस्तवारण्ये मिथो राजन् समर्थितः अरण्ये ते विवत्स्यन्ति चतुर्दश समास्तथा अहम् तदाशाम् धक्ष्यामि पितुस्तस्याश्च यातव अभिषेकविघातेन पुत्रराज्याय वर्तते मद्बलेन विरुद्धाय न स्याद्दैवबलम् तथा
प्रभविष्यति दुःखाय यथोग्रं पौरुषं मम ऊर्ध्वं वर्षसहस्रान्ते प्रजापाल्यमनन्तरम् आर्यपुत्राः करिष्यन्ति वनवासं गते त्वयि पूर्वराजर्षिवृत्त्या हि वनवासोऽभिधीयते प्रजा निक्षिप्य पुत्रेषु पुत्रवत्परिपालने सचेद्राजन्यकेकाग्रे राज्यविभ्रमशङ्कया नैवमिच्छसि धर्मात्मन् राज्यं रामत्वमात्मनि प्रतिजाने च ते वीरमाभूवं वीरलोकभाक् राज्यं च तव रक्षेयमहं वेलेव सागरम् मङ्गलैरभिषिञ्चस्व तत्र त्वं व्यापृतो भव अहमेको महीपाला नलं वारयितुं बलात् न शोभार्थारिमौ बाहु न धनुर्भूषणाय मे नासिराबन्धनार्थाय न शरास्तम्भहेतवः अमित्रमथनार्थाय सर्वमेतच्चतुष्टयम् न चाहं कामयेत्यर्थं यस्याच्छत्रुर्मतो मम असि नातीक्ष्णधारेण विद्युच्चलितवर्चसा प्रगृहीतेन वैशत्रुं वज्रिणं वा न कल्पये खड्गनिष्पेषनिष्पिष्टैर्गहना दुश्चरा च मे हस्त्यश्वरथि हस्तोरुशिरोभिर्भवितामही खड्गधाराहतामेद्य दीप्यमाना इवाग्नयः पतिष्यन्ति द्विषो भूमौ मेघा इव सविद्युतः बद्धगोधाङ्गुलित्राणे प्रगृहीतशरासने कथं पुरुषमानी स्यात् पुरुषाणां मयि स्थिते बहुभिश्चैकमत्यस्यन्नेकेन च बहूञ्जनान् विनियोक्ष्याम्यहं बाणान् नृवाजिगजमर्मसु अद्य मेऽस्त्रप्रभावस्य प्रभावः प्रभविष्यति राज्ञश्च प्रभुतां कर्तुं प्रभुत्वं च तव प्रभो अद्य चन्दनसारस्य केयूरामोक्षणस्य च वसूनां च विमोक्षस्य सुहृदां पालनस्य च अनुरूपाविमौ बाहू रामकर्म करिष्यतः अभिषेचन विघ्नस्य कर्तॄणां ते निवारणे ब्रवीमिकोऽद्यैव मया वियुज्यतां तवा सुहृत्प्राणयशस्सुहृज्जनैः यथा तवेयं वसुधावशा भवेत् तथैव मां शाधितवास्मि किङ्करः विमृज्य बाष्पं परिसान्त्यथा सकत्सलक्ष्मणं राघववंशवर्धनः उवाच पित्रोर्वचने व्यवस्थितं निबोध मामेष हि सौम्यसत्पथः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे त्रयोविंशः सर्गः। अथ चतुर्विंशः सर्गः। तं समीक्ष्य व्यवसितं पितुर्निर्देशपालने कौसल्या बाष्पसंवृद्धा वचो धर्मिष्ठमब्रवीत् अदृष्टदुःखो धर्मात्मा सर्वभूतप्रियं वदः मयि जातो दशरथात् कथमुञ्छेद वर्तयेत् यस्य भृत्याश्च दासाश्च मृष्टान्यन्नानि भुञ्जते कथं स भोक्ष्यते रामो वने मूलफलान्ययम् क एतच्छ्रद्दधेत् श्रुत्वा कस्य वा न भवेद्भयम् गुणवान्दयितो राज्ञः काकुत्स्थो यद्विवास्यते नूनं तु बलवान् लोके कृतान्तः सर्वमादिशन् लोके रामाभिरामस्त्वं वनं यत्र गमिष्यसि अयं तु मामात्मभवस्तवादर्शनमारुतः विलापदुःखसमिधो रुदिताश्रुहुताहुतिः चिन्ता बाष्पमहाधूमस्तवागमनचिन्तजः कर्षयित्वाधिकं पुत्रनिःश्वासायाससम्भवः त्वया विहीनामिह मां शोकाग्निरतुलो महान् प्रदक्ष्यते यथा कक्ष्यं चित्रभानुर्हिमात्यये कथं हि धेनुः स्वं वत्सं गच्छन्तमनुगच्छति अहं त्वानुगमिष्यामि यत्र वत्स गमिष्यसि यथा निगदितं मात्रा तद्वाक्यं पुरुषर्षभः श्रुत्वा रामोऽब्रवीद्वाक्यं मातरं भृशदुःखिता कैकेय्या वञ्चितो राजा मयि चारण्यमाश्रिते भवत्या च परित्यक्तो न नूनं वर्तयिष्यति भर्तुः किल परित्यागो नृशंसः केवलं स्त्रियाः स भवत्या न कर्तव्यो मनसापि विगर्हितः
यावज्जीवति काकुत्स्थः पिता मे जगतीपतिः शुश्रूषा क्रियतां तावत् स हि धर्मः सनातनः एवमुक्ता तु रामेण कौसल्या शुभदर्शना तथेत्युवाच सुप्रीता राममक्लिष्टकारिणम् एवमुक्तस्तु वचनम् रामो धर्मभृताम्बरः भूयस्तामब्रवीद्वाक्यम् मातरम् भृशदुःखिता मया चैव भवत्या च कर्तव्यम् वचनम् पितुः राजा भर्ता गुरुश्रेष्ठः सर्वेषामीश्वरः प्रभुः इमानि तु महारण्ये विहृत्य नव पञ्च च वर्षाणि परमप्रीत्या स्थास्यामि वचने तव एवमुक्ता प्रियम् पुत्रम् बाष्पपूर्णानना तदा उवाच परमार्ता तु कौसल्या सुतवत्सला आसाम् रामसपत्नीनाम् वस्तुम् मध्येन मे क्षमम् नय मामपि काकुत्स्थवनम् वन्याम् मृगीमिव यदि ते गमने बुद्धिः कृता पितुरपेक्षया तान् तथा रुदतीम् रामो रुदन् वचनमब्रवीत् जीवन्त्या हि स्त्रिया भर्ता दैवतम् प्रभुरेव च भवत्या मम चैवाद्य राजा प्रभवति प्रभुः न ह्यनाथा वयम् राज्ञा लोकनाथेन धीमता भरतश्चापि धर्मात्मा सर्वभूतप्रियम् वदः भवतीमनुवर्तेत स हि धर्मरतः सदा यथा मयि तु निष्क्रान्ते पुत्रशोकेन पार्थिवः श्रमम् नावाप्नुयात् किञ्चिदप्रमत्ता तथा कुरु दारुणश्चाप्ययम् शोको यथैनन्न विनाशयेत् राज्ञो वृद्धस्य सततम् हितम् चरसमाहिता व्रतोपवासनिरता या नारी परमोत्तमा भर्तारम् नानुवर्तेत सा च पापगतिर्भवेत् वर्तुः शुश्रूषया नारी लभते स्वर्गमुत्तमम् अपि या निर्नमस्कारा निवृत्ता देवपूजनात् शुश्रूषामेव कुर्वीत भर्तः प्रियहिते रता एष धर्मस्त्रिया नित्यो वेदे लोके श्रुतः स्मृतः अग्निकार्येषु च सदा सुमनोभिश्च देवताः पूज्यास्ते मत्कृते देवि ब्राह्मणाश्चैव सत्कृताः एवम् कालम् प्रतीक्षस्व ममागमनकाङ्क्षिणी नियता नियताहारा भर्तृशुश्रूषणे रता प्राप्स्यसे परमम् कामम् मयि पर्यागते सति यदि धर्मभृताम् श्रेष्ठो धारयिष्यति जीवितम् एवमुक्ता तु रामेण बाष्पपर्याकुले क्षणा कौसल्या पुत्रशोकार्ता रामम् वचनमब्रवीत् गमने सुकृताम् बुद्धिम् न ते शक्नोमि पुत्रका विनिवर्तयितुम् वीरनूनम् कालो दुरत्ययः गच्छ पुत्रत्वमेकाग्रो भद्रम् तेऽस्तु सदा विभो पुनस्त्वयि निवृत्ते तु भविष्यामि गतक्लमा प्रत्यागते महाभागे कृतार्थे चरितव्रते पितुरानृण्यताम् प्राप्ते स्वपिष्ये परमम् सुखम् कृतान्तस्य गतिः पुत्रदुर्विभाव्या सदा भुवि यस्त्वाम् सञ्चोदयति मे वच आविध्य राघव गच्छेदानीम् महाबाहो क्षेमेण पुनरागतः नन्दयिष्यसि माम् पुत्रसाम्ना श्लक्ष्णेन चारुणा अपीदानीम् सकालस्याद्वनात् प्रत्यागतम् पुनः यत्त्वाम् पुत्रकपश्येयम् जटावल्कलधारिणम् तथा हि रामम् वनवासनिश्चितम् ददर्श देवी परमेण चेतसा उवाच रामम् शुभलक्षणम् वचो बभूव च स्वस्त्ययनाभिकाङ्क्षिणी इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे चतुर्विंशः सर्गः। अथ पञ्चविंशः सर्गः। सा विनीयत मायासमुपस्पृश्य जलम् शुचि चकार माता रामस्य मङ्गलानि मनस्विनी न शक्यसे वारयितुम् गच्छेदानीम् रघूत्तमा शीघ्रम् च विनिवर्तस्व वर्तस्व च सताम् क्रमे यम् पालयसि धर्मम् त्वम् धृत्या च नियमेन च स वै राघव शार्दूलधर्मस्त्वामभिरक्षतु येभ्यः प्रणमसे पुत्रदेवेष्वायतनेषु च
ते च त्वामभिरक्षन्तु वने सह महर्षिभिः यानि दत्तानि तेऽस्त्राणि विश्वामित्रेण धीमता तानि त्वामभिरक्षन्तु गुणैः समुदितम् सदा पितृशुश्रूषया पुत्रमातृशुश्रूषया तथा सत्येन च महाबाहो चिरम् जीवाभिरक्षितः समित्कुशपवित्राणि वेद्यश्चायतनानि च स्थण्डिलानि च विप्राणाम् शैलावृक्षाः क्षुपाः हृदाः पतङ्गाः पन्नगाः सिंहास्त्वाम् रक्षन्तु नरोत्तम स्वस्ति साध्याश्च विश्वे च मरुतश्च महर्षिभिः स्वस्ति धाता विधाता च स्वस्ति पूषा भगोर्यमा लोकपालाश्च ते सर्वे वासवप्रमुखास्तथा ऋतवश्च ते सर्वे मासाः संवत्सराः क्षपाः दिनानि च मुहूर्ताश्च स्वस्ति कुर्वन्तु ते सदा श्रुतिस्मृतिश्च धर्मश्च पातु त्वाम् पुत्र सर्वतः स्कन्दश्च भगवान् देवः सोमश्च स बृहस्पतिः सप्तर्षयो नारदश्च ते त्वाम् रक्षन्तु सर्वतः ते चापि सर्वतः सिद्धा दिशश्च सरिगीश्वराः स्तुता मया वने तस्मिन् पान्तु त्वाम् पुत्र नित्यशः शैलाः सर्वे समुद्राश्च राजा वरुण एव च यौरन्तरिक्षम् पृथिवी वायुश्च सचराचरः नक्षत्राणि च सर्वाणि ग्रहाश्च सह दैवतैः अहोरात्रे तथा सन्ध्ये पान्तु त्वाम् वनमाश्रितम् ऋतवश्चापि षट्चान्ये मासाः संवत्सरास्तथा कलाश्च काष्ठाश्च तथा तव शर्म दिशन्तु ते महावनेऽपि चरतो मुनिवेशस्य धीमतः तथा देवाश्च दैत्याश्च भवन्तु सुखदाः सदा राक्षसानाम् पिशाचानाम् रौद्राणाम् क्रूरकर्मणाम् क्रव्यादानाम् च सर्वेषाम् मा भूत्पुत्रगते भयम् प्लवगा वृश्चिकादंशा मशकाश्चैव कानने सरीसृपाश्च कीटाश्च मा भूवन् गहने तव महाद्वीपाश्च सिंहाश्च व्याघ्रा वृक्षाश्च दंष्टृणः महिषाः शृङ्गिणो रौद्रा न ते द्रुह्यन्तु पुत्रक नृमांसभोजना रौद्रा ये चान्ये सर्वजातयः मा च त्वाम् हिंसिषः पुत्र मया सम्पूजितास्त्विह आगमास्ते शिवाः सन्तु सिद्ध्यन्तु च पराक्रमाः सर्वसम्पत्तयो राम स्वस्ति मान् गच्छ पुत्रक स्वस्ति तेऽस्त्वान्तरिक्षेभ्यः पार्थिवेभ्यः पुनः पुनः सर्वेभ्यश्चैव देवेभ्यो ये च ते परिपन्थिनः शुक्रः सोमश्च सूर्यश्च धनदोथयमस्तथा पान्तु त्वामर्चिता रामदण्डकारण्यवासिनम् अग्निर्वायुस्तथा धूमो मन्त्राश्चर्षिमुखच्युताः उपस्पर्शनकाले तु पान्तु त्वाम् रघुनन्दन सर्वलोकप्रभुर्ब्रह्मा भूतकर्तृतथर्षयः ये च शेषाः सुरास्ते तु रक्षन्तु वनवासिनम् इति माल्यैः सुरगणान् गन्धैश्चापि यशस्विनी स्तुतिभिश्चानुरूपाभिरानर्चायतलोचना ज्वलनम् समुपादाय ब्राह्मणेन महात्मना हावयामास विधिना राममङ्गलकारणात् घृतम् श्वेतानि माल्यानि समिधश्चैव सर्षपान् उपसम्पादयामास कौसल्या परमाङ्गना उपाध्यायः स विधिना हुत्वा शान्तिमनामयम् हुतहव्यावशेषेण बाह्यम् बलिमकल्पयत् मधुदध्यक्षतघृतैः स्वस्ति वाच्यम् द्विजांस्ततः वाचयामास रामस्य वने स्वस्त्ययनक्रिया ततस्तस्मै द्विजेन्द्राय राममाता यशस्विनी दक्षिणाम् प्रददौ काम्याम् राघवम् चेदमब्रवीत् यन्मङ्गलम् सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम् यन्मङ्गलम् सुपर्णस्य विनता कल्पयत्पुरा अमृतम् प्रार्थयानस्य तत्ते भवतु मङ्गलम् अमृतोत्पादने दैत्यान् घ्रतो वज्रधरस्य यत् अदितिर्मङ्गलम् प्रादात्तत्ते भवतु मङ्गलम् त्रीन् विक्रमान् प्रक्रमतो विष्णोरमिततेजसः यदासीन्मङ्गलम् राम तत्ते भवतु मङ्गलम्
ऋषयः सागराद्वीपा वेदा लोका दिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा इति पुत्रस्य शेषाश्च कृत्वा शिरसि भामिनी गन्धैश्चापि समालभ्य राममायतलोचना औषधीम् च सुसिद्धार्थाम् विशल्यकरणीम् शुभा चकार रक्षाम् कौसल्या मन्त्रैरभिजजाप च उवाचापि प्रहृष्टेव सा दुःखवशवर्तिनी वाङ्मात्रेण न भावेन वाचा संसज्जमानया आनम्यमूर्ध्वि चाघ्राय परिष्वज्य यशस्विनी अवदत्पुत्रमिष्टार्थो गच्छ राम यथा सुखम् अरोगम् सर्वसिद्धार्थमयोध्याम् पुनरागतम् पश्यामि त्वाम् सुखम् वत्स सन्धितम् राजवर्त्मसु प्रणष्टदुःखसङ्कल्पा हर्षविद्योतितानना द्रक्ष्यामि त्वाम् वनात् प्राप्तम् पूर्णचन्द्रमिवोदितम् भद्रासनगतम् राम वनवासादिहागतम् द्रक्ष्यामि च पुनस्त्वाम् तु तीर्णवन्तम् पितुर्वचः मङ्गलैरुपसम्पन्नो वनवासादिहागतः बद्ध्वाश्च मम नित्यम् त्वम् कामान् संवर्धयाहि भोः मयार्चिता देवगणाः शिवादयो महर्षयो भूतगणाः सुरोरगाः अभिप्रयातस्य वनम् चिरायते हितानि काङ्क्षन्तु दिशश्च राघव अतीव चाश्रप्रतिपूर्णलोचना समाप्य च स्वस्ति जनम् यथाविधि प्रदक्षिणम् चापि चकार राघवम् पुनः पुनश्चापि निरीक्ष्य सस्वजे तया हि देव्या च कृतप्रदक्षिणो निपीड्य मातुश्चरणौ पुनः पुनः जगामसीता निलयम् महायशाः स राघवः प्रज्वलितस्तया श्रिया इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे पञ्चविंशः सर्गः।